गणानां त्वा गणपति गुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदपानशृण्वन्नो दिभिः सीदसादनम्। सौन्दर्यलहरी श्लोकम् 31 सर्ववशीकरम् चतुष्षष्ट्यातन्त्रैः सकलमतिसन्धाय भुवनम् स्थितस्तत्तत्सिद्धि प्रसवपरतन्त्रैः पशुपतिः पुनस्त्वन्निर्बन्धात् अखिलपुरुषार्थैकघटना स्वतन्त्रं ते तन्त्रम् क्षितितलमवातीतरदिदम् चतुष्षष्ट्यातन्त्रैः सकलमतिसन्धाय भुवनम् स्थितस्तत्तत्सिद्धि प्रसवपरतन्त्रैः पशुपतिः पुनस्त्वन्निर्बन्धात् अखिलपुरुषार्थैकघटना स्वतन्त्रं ते तन्त्रं क्षितितलमवातीतरदिदम्। श्लोकम् 61 सकल कार्यजयं दीर्घायु। श्लोकम् 32 सकल कार्यजयं दीर्घायु। शिवशक्तिकामः क्षितिरतरवीशीतकिरणः स्मरोऽहं षट्चक्रः तदनु च परामारहरयः अमी हृल्लेखाभिः तिसृभिरवसानेषु घटिता भजन्ते वर्णास्ते तव जननि नामावयवताम् शिवशक्तिकामः क्षितिरतरविशीतकिरणः स्मरोऽहं षट्चक्रः तदनु च परामारहरयः अमीहिर्लेखाभिः तिसृभिरवसानेषु घटिता भजन्ते वर्णास्ते
तव जननि नामावयवताम् श्लोकम् 33 सकल सौभाग्यं पेर स्मरं योनिं लक्ष्मीं स्मरं योनिं लक्ष्मीं स्मरं योनिं लक्ष्मीं त्रितयमिदमादौ तव मनोः त्रितयमिदमादौ तव मनोः त्रितयमिदमादौ तव मनोः निदायैके नित्ये निदायैके नित्ये निदायैके नित्ये निरवधि महाभोगरसिकाः निरवधि महाभोगरसिकाः निरवधि महाभोगरसिकाः भजन्ति त्वां चिन्तामणि भजन्ति त्वां चिन्तामणि भजन्ति त्वां चिन्तामणि गुणनिबद्धाक्षवलयाः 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 शिवाग्नौ जुह्वन्तः शिवाग्नौ जुह्वन्तः शिवाग्नौ जुह्वन्तः सुरभिघृतधाराहुतिशतैः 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 स्मरं योनिं लक्ष्मीं हृदयमिदमादौ तव मनोः निधायैके नित्ये निरवधि महाभोगरसिकाः भजन्ति त्वां चिन्तामणि गुणनिबद्धाक्षवलयाः शिवाग्नौ जुह्वन्तः सुरभिघृतधाराहुतिशतैः सौन्दर्यलहरी श्लोकं 34 शेषशेषी भाव शरीरं त्वं शम्भोः शरीरं त्वं शम्भोः शरीरं त्वं शम्भोः शशिमिहिरवक्षोरुगयुगम् शशिमिगिरवक्षोरुगयुगम् शशिमिगिरवक्षोरुगयुगम् तवात्मानं मन्ये तवात्मानं मन्ये तवात्मानं मन्ये भगवति नवात्मानमनघम् भगवति नवात्मानमनघम् भगवति नवात्मानमनघम् अतः शेषशेषीत् अतः शेषशेषीत् अतः शेषशेषीत् ययमुभयसाधारणतया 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 स्थितः सम्बन्धो वा स्थितः सम्बन्धो वा स्थितः सम्बन्धो वा समरसपरानन्दपरयोः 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 शरीरं त्वं शम्भोः शशिमिहिरवक्षोरुगयुगम् तवात्मानं मन्ये भगवति नवात्मानमनघम् अतः शेषशेषीत् ययमुभयसाधारणतया स्थितः सम्बन्धो वा समरसपरानन्दपरयोः श्लोकं 35
क्षयरोग निवृत्ति। मनस्त्वं योमत्वं मनस्त्वं योमत्वं मनस्त्वं योमत्वं मरुदसि मरुत्सारति रसि मरुदसि मरुत्सारति रसि मरुदसि मरुत्सारति रसि त्वमापस्त्वं भूमिः त्वमापस्त्वं भूमिः त्वमापस्त्वं भूमिः त्वयि परिणतायां नहि परम् त्वयि परिणतायां नहि परम् त्वयि परिणतायां नहि परम् त्वमेव स्वात्मानम् त्वमेव स्वात्मानम् त्वमेव स्वात्मानम् परिणमयितुं विश्ववपुषा परिणमयितुं विश्ववपुषा परिणमयितुं विश्ववपुषा चिदानन्दाकारम् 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 शिवयुवति भावेन बिभृशे शिवयुवति भावेन बिभृशे शिवयुवति भावेन बिभृशे मनस्त्वं योमत्वं मरुदसि मरुत्सारतिरसि त्वमापस्त्वं भूमिः त्वयि परिणतायां नहि परम् त्वमेव स्वात्मानं परिणमयितुं विश्ववपुषा चिदानन्दागारं शिवयुवदि भावेन बिभृशे। श्लोकम् 36 सर्वव्याधिनिवारणं। तवाज्ञाचक्रस्थं तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं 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 परं शम्भुं वन्दे परं शम्भुं वन्दे परं शम्भुं वन्दे परिमिलितपार्श्वं परचिता परिमिलितपार्श्वं परचिता परिमिलितपार्श्वं परचिता यमाराध्यन् भक्त्या यमाराध्यन् भक्त्या यमाराध्यन् भक्त्या रविशशिशुचीनाम विषये रविशशिशुचीनाम विषये रविशशिशुचीनाम विषये निरालोके लोके निरालोके लोके निरालोके लोके निवसति हि भालोक भुवने निवसति हि भालोक भुवने निवसति हि भालोक भुवने तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भुं वन्दे परिमिलितपार्श्वं परचिता यमाराध्यन् भक्त्या रविशशिशुचीनाम विषये निरालोके लोके निवसति हि बालोक भुवने